نمو نمو ماما نعمل مش واسع بتاعت رد تتري اهم جي ميلت يسمين سمسكوت ديونا غريام لكتم كاب يوستا اپیکشتا ايدي پردرشتوان ادانيم تتر پرثمم بتاعت رد تتري دويوهو ययोः अंशयोः विस्मरणं मयि जातं तेषाम् उल्लेखः क्रियते तेषां विवरणं तयोः विवरणम् इदानीं क्रियते नाम प्रथमम् अहम् उक्तवान् संस्कृते लिखितुम् अत्र टङ्कणयन्त्रचित्रस्योपरि नोदनं कृत्वा संस्कृतमिति चयनं करणीयं तदनन्तरं वयं संस्कृते लिखितुं शक्नुमः इति उक्तवान् तदनन्तरं आङ्ग्लभाषायां पुनः लिखितुम् अत्र शूलस्योपरि नोदनं कृत्वा एवं किमपि आङ्ग्लभाषायां टङ्कनं कर्तुम् आङ्ग्ललिप्यां टङ्कनं कर्तुं वयं शक्नुमः अत्र एवम् अन्यं वक्तव्यम् आसीत् यत् वयम् अस्माकं टङ्कनयन्त्रे कण्ट्रोल् प्लस् न कण्ट्रोल् शिफ्ट् के इति नोदनं कुर्मः चेत् इत्युक्ते युगपदेव युष्माकं टङ्कनयन्त्रे कण्ट्रोल् शिफ्ट् के इत्येतेषां नोदनेन आङ्ग्लभाषालेखन लेखनयन्त्रात् संस्कृतलेखनयन्त्रं गन्तुं शक्नुमः इदानीम् अहं कण्ट्रोल् शिफ्ट् के नोदितवान् इदानीम् अहं संस्कृते किमपि लिखामि मध्ये अहं चिन्तयन्तु अहं आङ्ग्ललिप्यां किमपि लिखितुम् इच्छामि तदा पुनः कण्ट्रोल् शिफ्ट् के इति नोदनेन आङ्ग्ललिपिं लिखितुं शक्नोमि यत् भवन्तः द्रष्टुं शक्नुवन्ति तत् यत् टङ्कणयन्त्रस्य बृहत् चित्रं यदुपरि आगतं तद् गतम् इदानीम् इति पुनः दर्शयामि कण्ट्रोल् शिफ्ट् के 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 एवं वयं परिवर्तनं कर्तुं शक्नुमः आङ्ग्ललिपिलेखनसौलभ्यात् देवनागरीलिपि लेखनसौलभ्यम् अथवा विपरीते दिशि इदानीं तद्विहाय द्वितीयः अंशः आसीत् मया वक्तव्यमासीत् विशेषतः मम मात्रे च मम परिवारे वयं न केवलं संस्कृते लिखामः प्रायः कदाचित् कन्नडभाषायाम् अथवा कन्नडलिप्यां कन्नडभाषां वा हेब्बार्तमिळ्भाषां वा लिखितुं गच्छेम तदा अन्यं सूचितव्यम् आसीत् न केवलं संस्कृतं फोनेटिक् इति अस्ति तद्विहाय अहम् अत्र कथं गतवान् एवम् अत्र नोदितवान् इन्पुट् टूल् सेटिङ्ग्स् इति गतवान् तत्र वयं कन्नड इत्यपि इत्यस्यपि कन्नड फोनेटिक् इति अस्ति तस्यापि चयनं कर्तुं शक्नुमः एवं दक्षिणबाणस्य नोदनेन पुनः एतत् अत्र आगच्छति यथा संस्कृतस्य विषये कृतं तथा इव कन्नडविषया कन्नडस्य विषये अपि कर्तुं शक्नुमः तथैव हिन्दीलेखनाय देवनागरी फोनेटिक् इत्यस्मिन् अपि इत्यस्य अपि उपयोगं वयं कर्तुं शक्नुमः अहं तु हिन्दी अपि लिखामि मम हिन्दुस्वयंसेवकसङ्घस्य मित्रैः सह सम्भाषणे अथवा उत्तरभारतीयैः सह सम्भाषणे हिन्दी लेखनम् उपयोगाय भवति परं तु तत्र भेदः वर्तते हिन्दी लेखने या देवनागरी उपयुज्यते तस्मिन् किञ्चित् भिन्ना एव नियमाः उपयुज्यन्ते इत्यस्मात् कारणात् संस्कृतफोनेटिक् च देवनागरी फोनेटिक् इत्येतयोः कश्चन भेदः वर्तते भवतु नाम अहं मम कार्यालये एतेषां त्रीणां सृजने किञ्चित् अवधानं दत्तवान् एवम् ओके इति नोदनेन ते अपि अत्र इदानीम् आगच्छन्ति भवतु अस्य चलच्चित्रस्य मुख्यविषयः आसीत् यत् मम मनसि आसीत् तदा आसीत् कथं भिन्नानाम् अक्षराणां टङ्कनं कर्तुं साध्यम् आङ्ग्लाक्षराणां नोदनेन टङ्कनयन्त्रे इति मम विषयः आसीत् परन्तु
इदानीं किञ्चित् अन्येस्मिन् विषये अस्मिन् चलच्चित्रे उक्तम् इति कारणात् अग्रिमे चलच्चित्रे वक्तुम् अहम् इच्छामि. धन्यवादः. सर्वेषां शुभम् अस्तु.